विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातिश्च मे दीर्घायुष्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन् महादेवाय नमः। नमो हिरण्यबाहवे सेनाये दिशाञ्च पतये नमो नमो वृक्षेभ्यः हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्चराय किशीमते पतीनां पतये नमो नमो बब्लुषाय व्याधिनेर्नानां पतये नमो नमो हरिकेशायोपवीतिने तुष्टानां पतये नमो नमो भवस्य एद्यै जगदां पतये नमो नमो रुद्राय दधाविने क्षेत्राणां पतये नमो नमः स्यूताय अन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय तक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्छेर्घोषाय क्रन्तयते पक्षीनां पतये नमो नमः कृत्सविदाय प्रवाक्याय च नमः हिरण्याय च प्रपच्याय च नमः तिगुंशिलाय च क्षयनाय च नमः कपर्दिने च कुलस्तये च नमो गोष्ठ्या नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय च अवकल्पाय च नमो जघन्याय च भुक्न्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो नीलग्रीवाश्रुतिकण्ठादिवगुं रुद्रा उपश्रुताः ये वृक्षेषु सस्पिञ्चरा नीलग्रीव विलोहिताः ये भूतानामधिपतयो विशिकासः कपर्दिनः ये अन्नेषु विविद्यन्ति पात्रेषु पिपतो जनानि ये पथां पतिरक्षैलभृतायुयुधः ये तीर्थानि प्रचरन्ति शृगावन्तो निषङ्गिनः ये तावन्तश्च भूयागुंसश्च दिशो रुद्रा विपस्तिरे केशागुं सहस्रयोजने वधन्वानि धन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भवाति नीलग्रीवाश्रुतिकण्ठाः सर्वोपमायतनं वेद आयतनवान् भवति न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसुः परेण नान्ये செஞ்சடை வைத்த மணியே மாணிக்கவண்ணா நஞ்சேர் கண்ட வெண்கலையோ विशिकासः कपर्दिनः ये अन्नेषु विद्यन्ति पात्रेषु पिपतो जनानि ये पथा स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महं महिषां पदै पदै मुळियादे सेलुं कयलोत्रे